ॐ श्रौद्रार्हन्ति जनिरूण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यौणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 32 पाठः गतपाठः प्रवृत्तः। अस्मिन् 32 पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः। विगतपाठे आरब्धं सूत्रं ताच्छील्यवयोवचनशक्तिषु चानश् इति पठितवन्तः। तत्र येषु अर्थेषु द्योत्येषु कर्तरि चानश् प्रत्ययः भवति इत्युक्तं। भोगं भुञ्जानः इति उदाहरणं दृष्टम् इति विगतपाठे दृष्टमासीत्, परन्तु कवचं बिभ्राणः इति अपि च शत्रुं निघ्नानः इति उदाहरणद्वयं गते पाठे साधितम्। चानशन्तं ततः इन्धारयोः शत्रुकृच्छ्रिणि इति सूत्रं पठितम्। आभ्यां शत्रु स्यात् अकृच्छ्रिणिकर्तरि इति सूत्रस्य अर्थः दृष्टः। अधीयन् धारयन् इति उदाहरणद्वयं साधितम्। अकृच्छ्रिणि किं कृच्छ्रेण अधीते धारयति इति दलकृत्यं दृष्टम्। ततः द्विषो मित्रे इति अग्रिमं सूत्रं पठितम्। अस्य उदाहरणं द्विषन् शत्रुः इति पठितं। शत्रुप्रत्ययविधायकमेव इदं। ततः सुयो यज्ञसंयोगे इति सूत्रं पठितं। तत्र सुन्वन्तः इति उदाहरणं पठितं। सर्वे यजमानाः सत्रिणः इति। यजमानाः इत्यपि तत्र नैव, सुन्वन्तः उदाहरणमित्येव। सर्वे सुन्वन्तः, तस्य अर्थः उक्तः किं, सर्वे यजमानाः सत्रिणः इति। ततः अर्हः प्रशंसायाम् इति सूत्रं पठितम्। अर्हधातोः शत्रुप्रत्ययः प्रशंसार्थे गम्यमाने, अतः अर्हन् इति रूपं तत्र साधितं। ततः तत्र भ्राजभासध्रुविद्युतोर्जीप्रूजूरावस्तुवः क्विप् इति सूत्रात् पूर्वम् नैव, एतत् सूत्रं यावत्, एतत् सूत्रपर्यन्तम् आक्वेस्तच्छीलतद्धर्मतत्साधुकारिषु इति अधिकारः भवति इति तत्र उक्तं। क्विपम् अभिव्याप्य वक्ष्यमाणाः प्रत्ययाः तच्छीलतद्धर्मतत्साधुकारिषु कर्तृषु बोध्याः इति स्पष्टतया तत्र सूत्रार्थः उक्तः। तदनन्तरम् अस्माभिः तच्छीलादिषु कर्तृषु अग्रे तृन् इति प्रत्ययः तृन् इति सूत्रेण पठितः। तत्र कर्ता कटम् इति उदाहरणं दृष्टम्। तदनन्तरम् इष्णुच् प्रत्ययस्य विधानम् अग्रे पठितम्। तदर्थं सूत्रं पठितम्। अलङ्क्रिय निराक्रिय प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृदुवृधुः सहचर इष्णुच् इति। तत्र अलङ्करिष्णुः, निराकरिष्णुः, प्रजनिष्णुः, उत्पचिष्णुः, उत्पतिष्णुः, उन्मदिष्णुः, रोचिष्णुः, अपत्रपिष्णुः, वर्तिष्णुः, वर्धिष्णुः, सहिष्णुः, चरिष्णुः इत्यादीनि उदाहरणानि अस्माभिः साधितानि। ततः अणेश्छन्दसि इति सूत्रं पठितम्। अण्यन्तात् छन्दसि इष्णुच् भवति। वीरुधः पारयिष्णवः इति छन्दसः उदाहरणं तत्र दृष्टं, पारयिष्णव इति। ततः भुवश्च इति सूत्रं पठितं। छन्दस्येव तत्र भवति इति भविष्णुः इति उदाहरणं दृष्टं। तर्हि तत्र काव्यप्रयोगे इष्णुच् दृश्यते, काव्यं तु लौकिकं भवति इति चेत् तत्र उक्तं कथं तर्हि जगत्प्रभोः अप्रभविष्णु वैष्णवम् इति
तत्र उक्तं निरङ्कुशाः कवयः, नाम तेषां नियमनम् अस्माभिः कर्तुं न शक्यते। ततः उक्तं चकारः अनुक्तसमुच्चयार्थः इति। भ्राजिष्णुरिति वृत्तिः। एवं क्षयिष्णुः नैतत् भाष्ये दृष्टं, नाम केचन अन्ये विलौकिकाः प्रयोगाः अत्र साधिताः सन्ति, परन्तु भाष्ये तु एतेन अयं विचारः न दृश्यते इति उक्तम्। परन्तु अनुक्तसमुच्चयार्थः चकारः कर्तुमपि शक्यते, अन्यथा चकारस्य विशेषेण प्रयोजनं तु अत्र चिन्त्यं भवति। अतः चकारग्रहणम् अत्र आचार्यस्य लोकेऽपि क्वचित् इषुणुचः प्रवृत्तिं ज्ञापयति इत्यपि वक्तुं शक्यते इति पाठकैः अवधेयम्। ततः अग्रे अस्माभिः सूत्रं पठितं ग्लाजिस्थश्च स्नुः इति। सूत्रे पठितेभ्यः ग्लादिभ्यः ग्स्नु इति प्रत्ययः कर्तृर्थे भवति। तच्छीलादिषु कर्तृषु इत्यपि अत्र सर्वत्र सम्पद्यते। तच्छील तद्धर्म तत्साधुकारिषु कर्तृषु। तत्र छन्दसीति निवृत्तम् इत्युक्तम्। अयं ग्स्नुः गिद् भवति इत्युक्तं, कित् न भवति, अतः तेन स्थः ईत्वं तु न भवति। ग्लास्नुः इति सिद्ध्यति। जिष्णुः ग्लास्नुः इत्यत्र गित्वात् गुणः न भवति। जिष्णुः स्थास्नुः इति उदाहरणद्वयं च भवति। प्रकृते च ग्रहणसामर्थ्यात् भुवः अपि ग्स्नु प्रत्ययः भवति। शुकः किति इत्यत्र गकारप्रश्लेषात् अत्र अनिट् कृतम्, अनिट् नाम इट् न भवति, भूषुणुः इति रूपं सिद्धं भवति। ततः अस्माभिः वार्तिकं पठितं दंशेश्छन्दस्योपसङ्ख्यानम् इति। दंशधातोः अपि इषुणुचः उपसङ्ख्यानं कर्तव्यम् इति। दङ्क्षणवः पशवः इति पठितं। ततः त्रसि गृधि धृषिक्षिपेः क्नुः इति सूत्रमग्रिमं पठितं। त्रस्यादिभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु क्नुः प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। त्रस्नुः, गृध्नुः, धृष्णुः, क्षिप्नुः इत्यादयः प्रयोगाः दृष्टाः। क्षिप्नुः इत्यत्र णत्वम् आशङ्क्य अस्माभिः काचित् चर्चा कृता। तत्र तदेव, नाम क्षुब्नादिगणः आकृतिगणः दृश्यते, अतः णत्वाभावः अत्र प्रतिपादनीयः यदि, तर्हि तस्मिन् गणे अस्य शब्दस्य अन्तर्भावः कर्तुं शक्यते। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। ग्लाजिस्थश्च निवृत्तमिति व्याख्यानादिति भावः चादभुव इत्यनुकृष्यते। ग्लाजीस्था येषां द्वन्द्वात् पञ्चमी। ग्लाजिस्था भू इत्येभ्यः स्नुः स्यात् तच्छीलादिष्वित्यर्थः। ककार इति स्थास्नु इत्यत्र कित्वलक्षणं घुमास्था इति त्वमाशङ्क्याः गिदयमिति। सूत्रे चर्त्वेन ककारनिर्देश इति भावः गित्वान्न गुण इति। ङिति च इत्यत्र गस्य चर्त्वेन ककारान्तरप्रश्लेषादिति भावः। ननु भूषणुरित्यत्र इट् स्यात्। शुकः किति इति कित एव इण्निषेधात् अस्य च गित्वादित्यत आह शुक इति प्रश्लेषादिति चर्त्वेन इति भावः। त्रसि गृधि तच्छीलादिषु कर्तृष्विति शेषः। त्रस्नुरिति नेडवशीति नेट्। गृध्नुः तृष्णुरित्यत्र कित्वान्न गुणः। शमित्यष्टाभ्यः शमित्यष्टाव इत्यतः पठनीयमस्ति। एतावत्पर्यन्तः व्याख्याभागश्च गते पाठे अस्माभिः पठितः। अयं 32 पाठः पूर्वकृदन्तप्रकरणस्य अस्मत्कर्मे प्रवृत्तः अभूत्। अधुना तावत् प्रकरणस्यास्य अग्रिमः, नाम पूर्वकृदन्तप्रकरणस्यास्य अग्रिमः 33 पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे सूत्रं पठनीयम् अस्ति। व्याख्याता इङ्गितं करोति शमित्यष्टाभ्यः। मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते शमित्यष्टाभ्यो घिनुणु इत्यस्ति। इतः परम् अस्माभिः
घिनुण इति प्रत्ययः पठिष्यते कैश्चित् सूत्रैः। प्रायः ऊयः प्राक् निन्दहिंस् इति सूत्रं दृश्यते, ततः पूर्वम्। अस्तु, तत्र व्याख्याता कथयति इति शब्दः आदिपर्यायः प्रकृते वर्तते। शमादयः दिवादौ स्थिताः, एवं खलु। शमादयः अष्टौ धातवः दिवादौ ये स्थिताः ते अत्र परिगण्यमानाः वर्तन्ते। तत्र शम, तम, दम, श्रम, भ्रम, क्षम, क्लम, मद एते सन्ति। एते अष्टौ धातवः प्रयोजनविशेषेण एकत्रैव धातुपाठे पठिताः सन्ति। शमामष्टानां दीर्घश्यनि इत्यादिकमपि प्रयोजनं भवति। शमित्यष्टाभ्यो घिनुण् इत्यत्रापि प्रयोजनमस्ति एव। शम आदिः येषामिति शमिति, शम इति नाम शम इति येषामिति शमिति। इति शब्दः आदिपर्यायः इति उच्यमानमेव अस्ति। शमिति च अष्टौ च शमित्यष्टौ तेभ्यः शमित्यष्टाभ्यः बहुव्रीहि गर्भकर्मधारयः अत्र अवगन्तव्यः। शमित्यष्टाभ्यः इति पञ्चम्यन्तं भवति। घिनुण इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति शमादयः दिवादौ स्थिताः तेभ्यः अष्टाभ्यः, अष्टभ्यः इत्यपि वक्तुं शक्यते, अष्टाभ्यः इत्यपि वक्तुं शक्यते। सा व्यवस्था अस्माभिः शब्दाधिकारे पठिता वर्तते। सम्यक्। तेभ्यः अष्टाभ्यः घिनुण स्यात् तच्छीलादिषु इत्यर्थः, तच्छीलादिषु कर्तृषु इत्यर्थः। सम्यक्। नाम कर्तरि एव अयमपि प्रत्ययः। घित्वम् उत्तरसूत्रार्थं तत्र ज्ञातं भविष्यति। अकर्मकेभ्यः एव घिनुण इति भाष्यं तथापि अस्ति। मूले कथयति उकारः उच्चारणार्थः, एवं खलु। उकारस्य प्रयोजनमत्र नास्ति। इति कथयति कः? काशिकाकारः। तदेव कथयति इति काशिका अनुबन्ध इति भाष्यं। भाष्ये तु अनुबन्धत्वेन परिगणनं कृतं वर्तते। सम्यक्। तर्हि तत्र उदाह्रियते। व्याख्याता कथयति शमिनितरा, शमिनीतरेति। तत्र शम् धातोः घिनुण। तर्हि घिनुणः किम् अवशिष्टं? घकारस्य आपितसंज्ञा भवति। उकारः उच्चारणार्थकः वर्तते, णकारस्य तु इतसंज्ञा भवत्येव, एवं खलु। अतः प्रकृते तत्र इन् इति अवशिष्यते। घिन्, इन्, घकारः गतः, णकारः गतः, उकारः अपि गतः, इन् इति अवशिष्यते। अतः शम् इन्, शमिन् इति इन्नन्तं प्रातिपदिकमत्र सिद्धं भवति। कथयति शमिन् शब्दात् स्त्रियां नान्तलक्षणङीबन्तात् तरबन्तात् टाप्, नाम ङीबन्तः शब्दः शमिनी इति भवति। ततः तरपप्रत्ययः भवति। द्विवचनविभज्यो भवति तर्वीयसुनो इति किमपि। एवं खलु। कथयति मूले शमिनीतरा, शमिनीतरा इत्यत्र उगितश्चेति ह्रस्वविकल्पः इति सूत्रं समासप्रपञ्चने पठितं खलु। उगितः परा या नदी तदन्तस्य घादिषु तरप् इत्यस्य घसंज्ञा भवति खलु। ह्रस्वो वा स्यात्, विदुषितरा, विदुषीतरा, एवं तत्र साधितं खलु। तद्प्रकृतेपि शमिनीतरा, शमिनीतरा पुल्लिङ्गे चेत् शमी इति खलु भवेत्। प्रथमाविभक्तेः एकवचने शौच इत्यनेन इन्नन्तस्य उपधादीर्घे सति न लोपादिकं च कृत्वा शमी, शमिनौ, शमिनः। कथयति भाष्यमते उगित्वाध्रस्वः।
काशिकामते तु उगित्वा भावान्न ह्रस्वः। तर्हि अत्र भाष्यकाशिकयोः कश्चन भेदः दृश्यते। समीचीनम्। एवमपि भवितुमर्हति कदाचित् काशिकाकारस्य पूर्वतः तत्समये यः भाष्यपाठः आसीत् तस्मिन् कदाचित् उगित्वं नोक्तं स्यादपि, परन्तु सः विषयः अनुसन्धानस्य। भाष्येपि बहुत्र पाठभेदाः सन्ति इति भाष्यस्य सम्यक्तया अध्ययनेन ज्ञायते। अस्तु, अग्रे गति किम् उक्तवान्? काशिकामते उगित्वा भावान् न ह्रस्वः, न च ह्रस्वा भावेत् तजिरादिष्वा कृत्वसुजः इति पुंवत्वं शङ्क्यं संज्ञापूरण्योश्च इति निषेधात्। अग्रे किमुच्यते? ननु भाष्यरीत्या उगित्वाभ्युपगमे शमी शमिनौ इत्यादौ उगितजाम् इति नुं स्यात् इत्याशङ्क्य निराकरोति। न चैवमपि मूलप्रश्न न चैवं शमि नाम पुल्लिङ्गे शमिनौ इत्यादौ नुं प्रसङ्गः कुतः कथयति? झल्ग्रहणम् अपकृष्य झरन्तानामेव तद्विधानात्। कथयति? नपुंसकस्य झलचः इति उत्तरसूत्रात्। एवं खलु? क्व उगितजां सर्वनामस्थाने धातोः इत्यत्र झलग्रहणम् अनुकर्षणीयम् अग्रिमसूत्रे सूत्रात्। समीचीनं। झलन्तानामेव तर्हि नुम्। तर्हि प्रकृते तु नकारः यः अस्ति सः झल् प्रत्याहारे नान्तर्भवति खलु शमिन् इति शब्दस्य अन्ते, अतः अत्र नुमः प्रसङ्गः अपि न भवति। तर्हि एतच्च प्रकृतसूत्रे योरनाकौ इति च सूत्रे भाष्ये स्पष्टं सम्यक्। कथयति? शमादिभ्यो घिनुनि उपधावृद्धिमाशङ्क्याः नोदात्तेति। कथयति? नोदात्तोपदेशस्य मान्तस्यानाचमेः इति खलु। एतेन सूत्रेण तत्र अत उपधायाः इत्यनेन या वृद्धिः प्राप्ता भवति सा निषिध्यते। उपधायाः वृद्धिः न स्यात् चीणि ङीति ङीति कृति च इत्युक्तं खलु। उदात्तोपदेशस्य मान्तस्य अङ्गस्य आचमिवर्जितस्य इत्यपि तत्र अवधेयं। सम्यक्। शमी तमी दमी श्रमी भ्रमी क्षमी कमी प्रमादी, तत्र अष्टौ धातवः ये पठिताः तेभ्यः सर्वेभ्योऽपि घिनुणप्रत्ययं कृत्वा इमानि रूपाणि साधितानि। शमी शमिनौ शमिनः, तमी तमिनौ तमिनः, दमी दमिनौ दमिनः, शमी श्रमी श्रमिणौ श्रमिणः, भ्रमी भ्रमिणौ भ्रमिणः, क्षमी क्षमिणौ क्षमिणः, कमी कमिनौ कमिनः, प्रमादी प्रमादिनौ प्रमादिनः इति। प्रमादी पश्यन्तु अत्र घिनुणप्रत्ययः वर्तते इति। एषः विशेषः अत्र भवति। तत्र प्रमादी कथयति? मान्तत्वाभावान् वृद्धिनिषेधाः। एवम् नाम मान्तस्य नोदात्तोपदेशस्य मान्तस्य अनाचमेः इति सूत्रं न प्रवर्तते, अतः उपधः वृद्धिः भवत्येव प्रमादी इत्यत्र। अन्यत्र तु मान्तत्वम् अस्ति, अतः उपधः वृद्धिनिषेधः प्रवर्तत एव इति भावः। समीचीनम्। अग्रे इतोपि अत्र विचारः अस्ति, व्याख्यातः। ननु उत्पूर्वान् मदेः उन्मादीति कथं घिनुण? कुतः कथयति? अलङ्क्रियादिसूत्रे उत्पूर्वान् मदेः विशिष्य इष्णुचः विधानात् इत्यतः उत्पूर्वादित्यादिना मूलप्रश्ने। उत्पूर्वान् मदेः अलङ्क्रियादिसूत्रेण इष्णुजुक्तः वासरूपविधिना घिनुणपि। एवं खलु? स्वरूपे भेदः अस्ति, अतः उन्मादी इत्यपि सिद्ध्यति। सम्यक्। कथयति? ननु कथमत्र ताच्छीलिके घिनुनि वासरूपविधिप्रवृत्तिः
कुतः कथ्यते ताच्छीलिकेषु वासरूपविधिर् नास्ति इति निषेधात् इत्यतः आह ताच्छीलिकेष्विति मूले पश्यन्तु ताच्छीलिकेषु वासरूपविधिर् नास्ति इति तु प्रायिकं कथ्यते। इयं परिभाषा निन्दहिंसक्लिश इत्यादि वक्ष्यमाणसूत्रेण सूत्रे ज्ञापितेति भाष्ये स्पष्टं प्रायिकमिति। एतच्च सूददीपदीक्षश्च इति दीपग्रहणादिति जुचङ्क्रम्यतन्त्रम्येति सूत्रे भाष्ये स्पष्टम्। एवं नाम प्रायिकम् अस्ति, इदं सर्वत्र न प्रवर्तते, लक्ष्यानुरोधेन प्रवर्तते इति उच्यते। अस्य प्रयोजनम् अथवा परिभाषा तु एषा अग्रे पठनीया अस्ति, ताच्छीलिकेषु वासरूपविधिर्नास्ति इति। एवं तर्हि अधुना अस्मिन् सूत्रे एतावानेव विशेषः भवति, शमित्यष्टाभ्यो घिनुण इत्यत्र। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्याता इङ्गितं करोति सम्प्रचानुर्धान्यमान्य। मूले सूत्रं पश्यामः। सम्प्रचानुर्धान्यमान्य सपरिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमोह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजातिचरापचरामुषाभ्याः नश्च इति सुदीर्घम् अग्रिमं सूत्रं भवति। साक्षात् अव्यवहितम् अग्रिममेव भवति। घिनुणः एव अत्र विषयः वर्तते। सम्यक्। सूत्रे द्वे पदे स्तः। सम्प्रचानुर्धान्यमान्य सपरिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमोह दुष द्विष द्रुह दुह युजा क्रीड विविच त्यज रज भजातिचरापचरामुषाभ्या हनः इति प्रथमं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। समाहारद्वन्द्वः अत्र भवति। द्वितीयं च इति अव्ययपदं भवति। केषां समाहारः अस्ति इति व्याख्याता कथयति, पश्यन्तु। 27 वर्तन्ते इति पश्यन्तु किं कथयति। सम्पृच अनुरुध आङ्यम, अत्र सम उपसर्गपूर्वात् पृच् धातुः अस्ति, अनु उपसर्गपूर्वात् रुध अस्ति, आङ् उपसर्गपूर्वात् यम अस्ति, तथा आङ् यस आङ् उपसर्गपूर्वात् यस अस्ति, परिसृ परि उपसर्गपूर्वात् सृ धातुः, संसृज सन् उपसर्गपूर्वात् सृज धातुः, परिदेवि परि उपसर्गपूर्वात् अत्र देवि इति धातुः। एवं देवृदेवने इति धातुः स्तिपा इकानिर्देशः कृतः वर्तते। सम् उपसर्गात् ज्वर धातुः संज्वर इत्यत्र, परि उपसर्गपूर्वात् क्षिप धातुः परिक्षिप इत्यत्र। एवमेव परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युज आक्रीड विविच त्यज रज भज अतिचर अपचर आमुष अभ्याहन् अभि आङ् उपसर्गपूर्वात् हन् धातुः। येषां 27 द्वन्द्वात् पञ्चमी इति अत्र सूत्रस्य अर्थः भवति। क्षन्तव्यः, विग्रहः भवति। अर्थस्तु उक्तः एव मूले घिनुणस्य नाम शेषपूर्णेन सूत्रार्थस्य अर्थः मूले उक्तः दृश्यते। नाम एभ्यः घिनुणिति प्रत्ययः तच्छीलादिषु कर्तृषु द्योत्येषु भवति इति भावः। एकैकमपि उदाहरणं साधयामः। तत्र मूले अस्ति सम्पर्की नाम सम उपसर्गपूर्वात् पृच् धातुः इदम् उदाहरणं। सम् ततः पृच् घिनुणः इन् इति अवशिष्यते। अतः व्याख्यातः चजोः कुघण्यतोः इति कुत्वं सम् पृक् इन्। सम्यक्। लघुपदगुणः पुगन्तलघुपदस्य च सम्पर्क इन् सम्पर्किन्। अतः सम्पर्की सम्पर्किणौ सम्पर्किणः इति इत्यादीनि रूपाणि अत्र ज्ञेयानि। ततः अनुरोधी अनु उपसर्गपूर्वकात्
रुधधातुः रुधिर आवरणे पूर्वं तु पृचि सम्पर्के इति आसीत् तत्र रुधिर आवरणे इति धातुः वर्तते अनुरोधि इत्यादौ लघुपदगुणः इति कथयति सम्यक् तर्हि मूले अस्ति एव खलु अनुरोधि अनुरुद्ध इन् लघुपदगुणः इन् अर्थात् घिनु लघुपदगुणे सति अनुरोधिन् अनुरोधि अनुरोधिनौ अनुरोधिनः इत्यादयः प्रयोगाः भवन्ति अग्रे आङ् उपसर्गपूर्वक यम् इति धातुः वर्तते व्याख्याता कथयति अदुपधेषु उपधः वृद्धिः सम्यक् यथा आयामि तर्हि प्रकृते अतोपधायाः इत्यनेन उपधः वृद्धिः भवति आयामि प्रकृते यम उपरमे इति धातुः भवति आयामिन् इति शब्दः सिद्धः भवति आयामि आयामिनौ आयामिनः इदानीम् आङ् उपसर्गपूर्वकात् यसु प्रयत्ने इति धातोः घिनुणि आयासिन् इति शब्दः भवति आयासि मूले दत्तमस्ति खलु आयासि आयासिनौ आयासिनः परि उपसर्गपूर्वकात् सृगतौ इति धातोः घिनुणि तत्र अचञ्यणित् इत्यनेन वृद्धिः ऋ इत्यस्य स्थाने आर् इति वृद्धिः परिसार इन् परिसारिन् परिसारी परिसारिणौ परिसारिणः समीचीनं ततः व्याख्याता तु परिदेवी इति देवृदेवने इति धातोः विषये एव चर्चाम् आरब्धवान् अस्ति परन्तु वयं क्रमशः एव अग्रे गच्छामः अग्रे संसर्गी इति अस्ति एवं खलु सम् उपसर्गपूर्वकात् सृज विसर्गे इति धातुः अत्र भवति अत्र तु लघुपदगुणसम्बद्धः विशेषः भवति सम्यक् अतः संसृज इन् लघुपदगुणः संसर्ज इन् संसर्गिन् नैव संसर्जिन् तत्र प्रकृते चयोः कुगणितो इत्यनेन कुत्वेन गकारोऽपि भवति संसर्गिन् संसर्गी संसर्गिणौ संसर्गिणः ततः परिदेवी व्याख्याता कथयति अत्र देवृ देवने भवादिः दिव्यते स्तुण्यन्तस्य न ग्रहणं लाक्षणिकत्वात् अण्यन्तैः साहचर्यात् च इति कारणम् उक्तवान् अस्तु ततः लघुपदगुणः परिदेविन् इति शब्दः भवति परिदेवी परिदेविनौ परिदेविनः इत्यादीनि उदाहरणानि अत्र सिद्धानि भवन्ति ततः समुपसर्गपूर्वकज्वरधातोः घिनुणि उपधः वृद्धौ च संज्वारिन् इति शब्दः जायते संज्वारी संज्वारिणौ संज्वारिणः इत्यादीनि रूपाणि भवन्ति ततः परि उपसर्गपूर्वात् क्षिप प्रेरणे इति धातुः पूर्वं ज्वरधातुः तु रोगार्थकः एवं खलु अपि च ततः अपि पूर्वं सृजधातुः विसर्गार्थकः इति तु उक्तमेव अस्तु तर्हि परि उपसर्गपूर्वकात् क्षिपधातोः परिक्षेपिन् इति घिनुणि शब्दः सिद्धः भवति परिक्षेपी परिक्षेपिणौ परिक्षेपिणः सम्यक् ततः परि उपसर्गपूर्वकात् रटपरिभाषणे इति धातोः उपधः वृद्धौ न घिनुणि उपधः वृद्धौ च परिराटिन् इति शब्दः सिद्धः भवति परिराटी परिराटिनौ परिराटिनः सम्यक् ततः परि उपसर्गपूर्वकात् वदव्यक्तायां वाचि इति धातोः घिनुणि उपधः वृद्धौ च परिवादिन् इति शब्दः सिद्धः भवति परिवादी परिवादिनौ परिवादिनः इत्यादीनि उदाहरणानि अत्र भवन्ति ततः परि उपसर्गपूर्वकात् दहभस्मीकरणे इति धातोः घिनुणि परिदाही परिदाहिनौ परिदाहिनः इत्यादीनि उदाहरणानि भवन्ति ततः परिमोहि परि उपसर्गपूर्वकात् मोहवैचित्ये इति धातोः घिनुणि उपधः लघुपदगुणे च सति परिमोहि परिमोहिनौ परिमोहिनः इत्यादीनि रूपाणि भवन्ति ततः अग्रे दुष धातुः भवति सूत्रे दुषवैकृत्ये तस्मात् घिनुणि अत्र सोपसर्गः नास्ति धातुः केवलः मूलधातुः एव पठितः अस्ति अतः घिनुणि दोषिन् लघुपदगुणे च सति दोषिन् इति भवति अतः दोषी दोषिणौ दोषिणः सम्यक्
ततः द्वेष्टि द्विष अप्रीतौ इति धातोः घिनुणि सति लघुपदगुणे सति द्वेषिन् इति शब्दः भवति। द्वेषी द्वेषी द्वेषिणौ द्वेषिणः। ततः द्रोही तत्र द्रुहजिघांसायाम् इति धातुः भवति। घिनुणि सति लघुपदगुणे च सति द्रोही द्रोहिणौ द्रोहिणः। ततः द्रोही एतदनन्तरं द्रुह इति धातोः अनन्तरं दुह प्रपूर्ण इति धातुः भवति। अतः दुह घिनुण लघुपदगुणः दोहिन् इति शब्दः जायते। दोही दोहिनौ दोहिनः। ततः युजिर योगे युजसमाधौ वा ततः घिनुणि लघुपदगुणे च सति चतुः कुघण्यतो इत्यनेन कुत्वे सति तत्र योगी योगिनौ योगिनः इति उदाहरणं सिद्धं भवति। ततः आङ् उपसर्गपूर्वकः क्रीडधातुः पठितः खलु सूत्रे। अतः प्रकृते आक्रीड घिनुण तस्य इन् अवशिष्यते आक्रीडिन् इति शब्दः सिद्धः भवति। आक्रीडी आक्रीडिनौ आक्रीडिनः इत्यादीनि अत्र रूपाणि भवन्ति। ततः वि उपसर्गपूर्वकः विचिरधातुः विच् इति पठितः। विच् नाम विचिरधातुः। इतः पूर्वं क्रीडधातुः आसीत्, सः तु विहारार्थकः भवति। विचिरधातुः एवं तस्य विच् इति अवशिष्यते। विच् घिनुण लघुपदगुणः अपि च कुत्वं भवति। चकारस्य स्थाने ककारः आगच्छति। विवेक इन् विवेकिन् सम्यक्। विवेकी विवेकिनौ विवेकिनः। अग्रे त्यज धातुः भवति। त्यज हानौ। अतः तत्र घिनुणि उपधा वृद्धौ च त्याज इन् चतुः गण्यतो इति कुत्वं त्याग इन् त्यागी त्यागिनौ त्यागिनः इत्यादीनि रूपाणि भवन्ति। ततः अग्रे धातुः भवति रञ्ज रागार्थकः धातुः, यः रज इति रूपेण पठितः वर्तते नोपधः। ततः घिनुण भवति। अपि च तत्र प्रकृते नकारलोपः द्रष्टव्यः, निपातनमेव द्रष्टव्यं। तत्र अनिदिताम् इत्यस्य तु कदाचित् प्रवृत्तिः न स्यात्। अतः निपातनेनैव न लोपः अत्र द्रष्टव्यः। रज घिनुण उपधावृद्धिः राज इन् चतुः गण्यतो इति न कुत्वं राग इन् रागिन् रागी रागिणौ रागिणः इत्यादीनि रूपाणि अत्र सिद्धानि भवन्ति। रञ्जरागे इति धातुः खलु। अतः ततः अग्रे भागी इति कथयति मूले। तत्र भजसेवायाम् इति धातुः भवति। अस्मात् घिनुणि उपधावृद्धौ कुत्वे च भागिन् इति शब्दः भवति। भागी भागिनौ भागिनः। ततः अति उपसर्गपूर्वकात् चरधातोः चरगतिभक्षणयोः घिनुणि उपधावृद्धौ च अतिचारिन् इति अत्र शब्दः सिद्धः भवति। तस्य अतिचारी अतिचारिणौ अतिचारिणः इत्यादीनि रूपाणि भवन्ति। तथा अपौपसर्गपूर्वकात् चरगतिभक्षणयोः अग्रे अपचर इति पठितं खलु सूत्रे। अतः घिनुणि उपधावृद्धौ च अपचारिन् इति शब्दः भवति। अपचारी अपचारिणौ अपचारिणः। ततः आङ् उपसर्गपूर्वकात् मुषस्ते ये एवं खलु तत्र सूत्रे आमुष इति पठितं खलु। तस्य उदाहरणम् आमोषि इति मूले दृश्यते। तत्र आङ् उपसर्गपूर्वकात् मुषधातोः घिनुणि उपधः लघुपदगुणे च सति आमोषिन् इति शब्दः सिद्धः भवति। आमोषि आमोषिणौ आमोषिणः इति तत्र सिद्धं भवति। ततः अभ्याघाती इति अन्तिममस्ति। व्याख्याता कथयति नाम अत्र अभि आङ् उपसर्गपूर्वकात् हन् धातुः भवति। घिनुण भवति उपधावृद्धिः भवति। व्याख्याता कथयति हनस्तोचण्निलोः इति तत्त्वं हो हन्ते ऋणेषु इति कुत्वम्। अतः अभ्याघातिन् इति मूलशब्दः सिद्धः भवति। अभ्याघाती अभ्याघातिनौ अभ्याघातिनः इत्यादयः प्रयोगाः अत्र सिद्धाः भवन्ति। समीचीनम् इति एतावान् विशेषः सम्प्रचानुर्धान्येति इत्यादिसूत्रस्थः भवति। इमानि उदाहरणानि भवन्ति। इदानीं वयं
अग्रिमं घिनुण प्रत्यय विधायकं सूत्रं पठामः। व्याख्याता इंगितं करोति वौ काशालास मूले पश्यामश्चेत् वौ काशालासकत्थस्रम्भः पुनः वदामि वौ काशालासकत्थस्रम्भः इति अस्ति। अत्र वौ इति सप्तमी विभक्तेः एकवचनं भवति वि इति एतस्य शब्दस्य। अपि च तत्र काशालसकत्थस्रम्भः इति पञ्चम्यन्तं भवति। सम्यक् व्याख्याता कथयति काशालसकत्थस्रम्भः येषां द्वन्द्वात् पञ्चमी नाम समाहारद्वन्द्वात् पञ्चमी। सूत्रार्थमपि कथयति एभ्यः घिनुण स्यात् ताच्छील्यादिष्वित्यर्थः ताच्छील्यादिषु कर्तृषु इत्यर्थः। सम्यक् तर्हि विउपसर्गपूर्वकात् कषहिंसार्थकः यः धातुः तस्मात् घिनुणि उपधावृद्धौ च विकाशिन् इति तत्र सिद्ध्यति। अतः विकाशी विकाशिणौ विकाशिणः इत्यादीनि रूपाणि अत्र भवन्ति। एवं वि उपसर्गपूर्वकात् लसश्लेषक्रीडनयोः इति धातोः घिनुणि उपधावृद्धौ च विलासिन् इति सिद्ध्यति। अतः विलासी विलासिनौ विलासिनः इमानि रूपाणि भवन्ति। अग्रे कत्थधातुः वर्तते वि उपसर्गपूर्वकात् कत्थश्लाघायाम् इति धातुः पूर्वं पठितः खलु। घिनुणि उपधावृद्धौ नैव उपधावृद्धिः तु अत्र न भवति यतो उपधायाम् अकारः एव नास्ति। अत्र तु तकारः अस्ति उपधावर्णः। अस्तु तर्हि विकत्थिन् इति जायते शब्दतः तस्य विकत्थी विकत्थिनौ विकत्थिनः इत्यादीनि रूपाणि भवन्ति। ततः विउपसर्गपूर्वात् स्रम्भुविश्वासे स्रम्भ इति अस्ति खलु अन्त्यः विश्वासार्थकः सः धातुः। घिनुणि विस्रम्भिन् इति शब्दः जायते। अतः विस्रम्भी विस्रम्भिणौ विस्रम्भिणः इत्यादीनि उदाहरणानि अत्र सिद्धानि भवन्ति। सम्यक् इति एतावान् कश्चन विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। मूले व्याख्यायां च अग्रे सूत्रं दृश्यते अपे च लशः इति। तत्र अपे इति सप्तम्यन्तं पदं भवति च इति अव्ययपदं भवति लशः इति पञ्चम्यन्तं पदं भवति। तच्छीलादयः अर्थाः अनुवर्तन्ते शमित्तिष्ठाभ्यो घिनुणित्यतः घिनुण अनुवर्तते। व्याख्याता कथयति चाद्वापीति चाद्वाविति मूले उक्तं चाद्वौ नाम अप उपसर्गे अपि वि उपसर्गे अपि नाम चकारात् वि इति उपसर्गस्य अत्र ग्रहणं क्रियते इति भावः। व्याख्याता कथयति वौ उपपदेऽपि इत्यर्थः। सूत्रार्थं च कथयति अपे वौ च उपपदे लशो घिनुण् इत्यर्थः ताच्छीलादिष्वेव ताच्छीलादिषु कर्तृषु इत्यपि तत्र अवगन्तव्यम्। तर्हि तत्र नाम प्रकृते अप उपसर्गपूर्वकः लश इति धातुः भवति। धातुपाठे एतं धातुं पश्यामश्चेत् कान्त्यर्थकः लशकान्तौ इति धातुः भवति। अतः तत्र उपधा नाम घिनुणि परतः उपधावृद्धौ च अपलाशिन् विलाशिन् इति रूपद्वयं सिद्धं भवति। अपलाशी अपलाशिणौ अपलाशिनः विलाशी विलाशिणौ विलाशिनः। विशिष्टार्थज्ञानाय तु कोशोऽपि द्रष्टव्यः। धातोः अर्थान्तरमादाय कदाचित् अर्थान्तरमपि उक्तं स्यात्। अस्तु अग्रिमं सूत्रं पठनीयं। घिनुण प्रत्ययविधायकमेव अस्ति। व्याख्याता इंगितं करोति प्रेलप मूले पश्यामश्चेत् प्रेलप श्रुद्रुमथवदवसः इति दृश्यते।
प्रे इति सप्तम्यन्तं भवति, लपसृद्रुमथवदवसः इति पञ्चम्यन्तं भवति। व्याख्याता कथयति लप सृ दृ मथ वद वस् कति सन्ति? षट् सन्ति। येषां षण्णां द्वन्द्वात् पञ्चमी। सम्यक्। सूत्रार्थञ्च कथयति यतः तच्छीलादयः अर्थाः अनुवर्तन्ते, घिनुण इति च अनुवर्तते। व्याख्याता कथयति प्रे उपपदे एभ्यः नाम लपादयः ये अत्र पठिताः वर्तन्ते, घिनुण स्यात् ताच्छीलादिष्वित्यर्थः, नाम तच्छीलादिषु कर्तृषु गम्यमानेषु इति भावः। समीचीनं। तर्हि तत्र प्र उपसर्गपूर्वकात् लपव्यक्तायां वाचि घिनुणि उपधावृद्धौ च प्रलापिन् इति शब्दः सिद्धः भवति। प्रलापिनं, प्रलापी, प्रलापिनौ, प्रलापिनः इत्यादीनि उदाहरणानि तत्र भवन्ति। सम्यक्। ततः प्रसारी प्र उपसर्गपूर्वकात् सृ गतौ इति धातुः घिनुणीणीति परतः चुण्यणिति निवृद्धौ प्रसार इन् प्रसारिन् इति शब्दः सिद्धः भवति। प्रसारिन्, प्रसारिणौ, प्रसारिणः। अग्रे धातुः अस्ति दृ इति, दृ गत्यर्थकः, दृगतौ एवं खलु। अतः प्रकृतसूत्रेण प्र उपसर्गपूर्वकात् दृधातोः घिनुण वृद्धिः आवादेशः प्रद्राविन् इति शब्दः सिद्धः भवति। प्रद्रावी, प्रद्राविणौ, प्रद्राविणः। सम्यक्। ततः प्रमाथी इति अग्रे भवति। प्रौसर्गपूर्वात् मथ विलोडनार्थकात् धातोः तत्र घिनुणं भवति। अतः प्रमाथी तत्र उपधावृद्धिः च प्रमाथी, प्रमाथिनौ, प्रमाथिनः। सम्यक्। ततः वद धातुः अग्रिमः। प्रौसर्गवात् वद धातोः प्रकृतसूत्रेण घिनुणि उपधावृद्धौ च प्रवादिन् इति शब्दः सिद्धः भवति। प्रवादी, प्रवादिनौ, प्रवादिनः इमानि रूपाणि अत्र ज्ञेयानि। ततः प्रौसर्गपूर्वकात् वसधातुः निवासार्थकः। प्रवासी, प्रवासिनौ, प्रवासिनः इति अन्तिमं च इदम् उदाहरणमत्र भवति। मूले क्रमेण सर्वाणि उक्तानि सन्ति इति घिनुण प्रपञ्चः। अग्रे ङी पठनीयः अस्ति। प्राग्युचः नाम युच अग्रे पठिष्यति। ततः पूर्वं सूत्रद्वयम् अत्र पश्यन्नस्मि। अग्रे किञ्चन अन्यदपि सूत्रं भवेत् यदि तद्द्रष्टव्यम्। अस्तु, सूत्रं पठनीयं। सूत्रं प्रति व्याख्याता इङ्गितं करोति निन्दहिंस इत्युक्त्वा। मूले पश्यामश्चेत् तत्र सूत्रमस्ति निन्दहिंसक्लिशखादविनाशपरिक्षिपपरिरटपरिवादिव्याभाषासूयो इत्यस्ति। सम्यक्। सूत्रे द्वे पदे स्तः। निन्दहिंसक्लिशखादविनाशपरिक्षिपपरिरटपरिवादिव्याभाषासूयः इति प्रथमा विभक्तिः भवति। पञ्चम्यर्थे प्रथमा अस्ति इति वक्ष्यते अग्रे। द्वितीयं पदं भवति ङी। सम्यक्। व्याख्याता कथयति निन्द हिंस क्लिश खाद विनाश परिक्षिप परिरट परिवादि व्याभाषा असूय कति सन्ति? 12 सन्ति। येषां द्वादशानां द्वन्द्वः, इतरेतरयोगद्वन्द्वः। असूयः अत्र समाहारः एव अस्ति, परन्तु समाहारेऽपि पुल्लिङ्गतया एकवचनम् अत्र आर्षत्वेन, नाम पुल्लिङ्गमत्र आर्षत्वम् आर्षं भवति इति भावः। यदि इतरेतरयोगद्वन्द्वः स्वीकर्तव्यः तर्हि एकवचनम् आर्षम् इति वा वक्तव्यम्। एवं खलु व्याख्याता कथयति खलु पञ्चम्यर्थे प्रथमे इति। एतद् मूले उक्तं पञ्चम्यर्थे प्रथमा। सौत्रं पुंस्त्वम् एकवचनं वेति भावः। नाम पुंस्त्वं यदि तर्हि, नाम समाहारे अपि पुंस्त्वं यदि तर्हि तत् सौत्रत्वात् निर्वाह्यम्। इतरेतरयोगद्वन्द्वेपि एकवचनं चेत् तदपि सौत्रत्वेन निर्वाह्यम्।
ऊकालोज्झ्रस्वदीर्घप्लुतः इत्यत्र यथा तद्वत्। अस्तु। आम्, तर्हि प्रकृते कः सूत्रार्थः इति चेत् निन्दादिभ्यः तच्छीलादिषु अर्थेषु गम्यमानेषु ऊञ् इति प्रत्ययः भवति। यथा तच्छील तद्धर्म तत्साधुकारिषु इति अधिकारः न विस्मर्तव्यः। आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु, क्विपः पूर्वं। अस्तु। आम्, तर्हि व्याख्याता अग्रे कथयति विनाशेति विपूर्वस्य नशेरण्यन्तस्य भाविना निलोपेन निर्देशः। एवं खलु। तत्र आदौ मूले उदाहरणं दत्तमस्ति खलु, तत् साधयामः। ततः विनाशशब्दस्य यदा चर्चा भविष्यति तदा तत्र पश्यामः। तत्र अस्तु, उदाहरणानि क्रमशः व्याख्यात्रापि उच्यमानानि सन्ति। तर्हि आदौ ये विशेषाः सन्ति तान् पठामः। कथयति विनाश इति विपूर्वकस्य नशेः ण्यन्तस्य भाविना निलोपेन निर्देशः। ण्यन्तस्य भाविना निलोपेन निर्देशः, नाम तत्र निलोपेन निर्देशः कृतः वर्तते विनाश इत्येतस्य। अस्तु, ण्यन्तः एव ग्राह्यः इति भावः। शकारात् अकारः उच्चारणार्थः। क्व विनाश इत्यत्र केचित् तु विनाशी इति ण्यन्तमेव पठन्ति सूत्रे। परिवादीति तु ण्यन्तमेव सूत्रे, परिवादीति तु ण्यन्तमेव। असूयेति कण्ड्वादियगन्तः। सम्यक्। इति विशेषाः यत्र यत्र सन्ति ते उक्ताः। अधुना उदाहरणानि पश्यामः। मूले तत्र सूत्रे प्रथमः धातुः पठितः निन्द। तत्र मूलतः धातुः भवति णिदि कुत्सायाम् अणोपदेशः। अणोनः इति भवति निद् इति। तत्र किम् इदुतोनुं धातोः नुम् अपि भवति। निन्दधातोः प्रकृतसूत्रेण निन्दहिंसक्लिशखादविनाश इत्यादिना ऊञ् इति प्रत्ययः भवति। निन्द उ योरनाको इत्यनेन अकादेशः भवति निन्द अक निन्दक निन्दकनिन्दकौ निन्दकाः इत्यादीनि रूपाणि अत्र भवन्ति। हिंस धातोः हिंसकः हिसि हिंसायाम् इति भवति। नुमागमः प्रकृतसूत्रेण ऊञ्, अपि च ऊञः स्थाने अकादेशः, अपि च तत्र हिंस अकहिंसक इति रूपं सिद्धं भवति। एवं खलु। अग्रे इत्यादि इति मूले उक्तं खलु। इत्यादिनाम् अन्यानि उदाहरणानि अपि एवमेव ज्ञातव्यानि। व्याख्याता क्लिशधातोः उदाहरणं कथयति। क्लेशकः क्लिश उपतापे इति धातुः भवति अत्र। क्लिशधातोः ऊञ्, तस्य अकादेशः लघुपदगुणः च क्लेशक क्लेशकः। अग्रे धातुः अस्ति खाद्, खादृभक्षणे इति धातुः भवति अत्र। सम्यक्। अतः खादकः इति सिद्ध्यति। सम्यक्। विनाशकः अग्रे विउतरपूर्वकनशधातुः ण्यन्तः अस्ति इत्युक्तं खलु। विनाशि अक। सम्यक्। तत्र अणेर्णिटि इत्यनेन अणेर्लोपः अपि द्रष्टव्यः। विनाशकः। सम्यक्। अग्रे धातुः अस्ति परिउतरपूर्वकः क्षिपधातुः, क्षिपप्रेरणे। लघुपदगुणः भवति परिक्षेप अक, नाम ऊयः अक, परिक्षेपकः। परि उपसर्गपूर्वकः रटपरिभाषणे इति धातुः अत्र गृहीतः वर्तते। सम्यक्। अत्र अदुपदः अयं धातुः इति कृत्वा एवं
उपधावृद्धिः अतोपधायाः इत्यनेन भवति। अतः परिराट अक परिराटकः एवं परियोजरूपरूगात् वदधातोः उञ् वदव्यक्तायां वाचो रटधातुः रटधातुः च रटपरिभाषणे वेदव्यक्तायां वदधातुः च वदव्यक्तायां वाचि इति च अर्थे। सम्यक्। अतः परिवाद अक परिवादकः। अग्रे किमुक्तं व्याभाष नाम वि आङ् उपसर्गपूर्वकात् भाषव्यक्तायां वाचि इति धातुः वर्तते। व्याभाष अक व्याभाषकः। सम्यक्। ततः अन्त्यः धातुः असूय इति कण्ड्वादिः गृहीतः इत्युक्तं खलु। तर्हि असूय इति धातोः निन्दहिंसक्लिश इत्यादिना अक इति भवति। अतो लोपः इत्यनेन यकारोत्तरवर्तिनः अकारस्य लोपः भवति। असूयक विभक्तिकार्ये असूयकः इति सिद्धं भवति। सम्यक्। अग्रे कथयति ननु असूयो वुञ् इति असूयतेः एव मुञ् विधीयताम् इति कर्तुं तत्र आकारः लुप्तः न योजितः वर्तते। एवं खलु असूयो वुञ् नाम इति सूत्रं क्रियताम्। असूयो इति असूयतेः एव वुञ् विधीयतां न तु निन्दादिभ्योऽपि तेषां णुलैव सिद्धेः। एवं खलु णुल् प्रत्ययः क्रियतां सेत्स्यति खलु कर्तरि। सम्यक्। कथयति लित् स्वर ञित् स्वरयोस्तु नास्ति विशेषः। नाम इत् स्वर ञित् नाम णुल् लित् अस्ति उञ् ञित् अस्ति विशेषः नास्ति। कुतः उभयथाप्याद्युदात्तत्वात् आद्युदात्तत्वमेव भवति उभयथापि। कथयति असूयतेस्तु णुलि लिति इति प्रत्ययात् पूर्वः उकारः ऊकारः उदात्तः। उञ् तु नित्यादिर्नित्यम् इति धातोः अकारः उदात्तः इति विशेषः। तस्मात् असूयतेरेव उञ् विधिः इति युक्तम् इत्यतः आह णुला सिद्धे इति मूले पश्यन्तु। णुला सिद्धे उञ् वचनं ज्ञापकं किन्निमित्तं ज्ञापकं तच्छीलादिषु वासरूपन्यायेन त्रिजादयो नेति। एवं किल। तत्र पूर्वम् एका परिभाषा पठिता खलु ताच्छीलिकेषु वासरूपविधृणास्ति। कथयति त्रिजादयो नेति नाम पक्षे अत्र त्रिजादयः न भवन्ति इति भावः। पश्यन्तु किं कथयति तच्छीलादिषु वासरूपविधिसत्त्वे हि तद्विषये णुलः स्वरूपतया ऊयानित्यं बाधे अपि त्रिजादयः स्युः। त्रिजादयः तु भवेयुरेव खलु। अत्र अप्रवृत्तौ तु त्रिनिति सूत्रेण तच्छीलादिषु त्रीणि प्राप्ते ऊञ् विधिरनर्थकः। एवं खलु। ऊञ् विधिः अर्थवान् भवति। अतः तच्छीलादिषु वासरूपविधिर्न प्रवर्तते इति भावः। इदञ्च प्रायिकं तत्फलं तु उत्पूर्वान्मदेः अलङ्क्रियासूत्रेण इष्णुजुक्तः वासरूपविधिना घिर्णपीति मूले एव अनुपदम् उक्तम् इति भावः। अतः सर्वदापि अवधानं कर्तव्यं यत् ताच्छीलिकेषु वासरूपविधिर्नास्ति इति न्याये ज्ञापकं भवति निन्दहिंसक्लिश इत्यादि सूत्रं। तत् स्पष्टमुक्तं णुला सिद्धे उञ् वचनं ज्ञापकं यत् तच्छीलादिषु वासरूपन्यायेन त्रिजादयो नेति। ताच्छीलिकेषु वासरूपविधिर्नास्ति इति परिभाषा विशिष्टा अत्र अस्माभिः पठिता। उद्ग्रन्थे यदि अत्रत्यः विचारः अवगतः तर्हि उद्ग्रन्थे अस्याः परिभाषायाः अवगमने अधिकः क्लेशः न भविष्यति। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते
व्याख्याता इङ्गितं करोति। देविकृशोः मूले पश्यामः चेत् सूत्रं दृश्यते देविकृशोश्चोपसर्गे इत्यस्ति। तत्र देविश्च कृषि च देविकृशौ तयोः देविकृशोः षष्ठी विभक्तेः द्विवचनं भवति। पञ्चम्ये तथैव षष्ठी एषा। उपसर्गे इति तु सप्तम्यन्तं भवति। तच्छीलादयः अर्थाः अत्र लभ्यन्ते। वर्तमानार्थोऽपि अस्ति वर्तमाने लट् इत्यनेन, अपि च निन्दहिंसक्लिशकाद्विनाश् इत्यतः मुञ् इत्यनेन वर्तते। धातोः प्रत्ययः प्रश्च इत्यादिकं तु अस्ति एव। सम्यक्। व्याख्याता कथयति देवीति चुरादिण्यन्तस्य दिवुक्रीडा इत्यस्य च ग्रहणं। दिवुक्रीडा विजिगीषा इत्यादिषु अर्थेषु अस्ति खलु धातुः दिवादिगणस्थः, सोऽपि अत्र गृह्यते। सूत्रार्थं कथयति उपसर्गे उपपदे देवयतेः कृषेश्च तच्छीलादिषु उञ् स्यादित्यर्थः। तच्छीलादिषु कर्तृषु। सम्यक् एवं खलु। तत्र साक्षात् मूले उदाहरणं दत्तं किम् आवेदकः इति। तर्हि आङ् उपसर्गपूर्वकात् दिवधातोः उञ् लघुपदगुणः अकादेशः आवेदकः, क्षन्तव्यः आवेदक इति न आदेवकः इति। मया विपरीतमेव, मया विदधातुः एव भ्रमवशात् गृहीतः आसीत्। एवं खलु। आवेदनस्य कर्ता आवेदकः। एवञ्च आक्रोशकः कृशधातुः खलु। कृश आह्वाने रोदने च अस्ति खलु धातुः। लघुपदगुणः भवति। उ इत्येतस्य अकादेशश्च आक्रोशक विभक्तिकार्यकृते आक्रोशकः इति सिद्ध्यति। सम्यक्। ततः दलकृत्यम् अत्र उच्यते। उपसर्गे किं देवयिता इत्यस्ति। तदा तु प्रकृते तृणेव भवति इति भावः तच्छीलादिषु अर्थेषु। अतः देवयिता अपि च क्रोष्टा अत्रापि तृणेव भवति इति भावः। मुयि न भवति, यतः उपसर्गः अत्र नास्ति इति भावः। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रे सूत्रं वर्तते। व्याख्याता इङ्गितं करोति चलन। मूले पश्यामश्चेत् चलनशब्दार्थादकर्मकाद्युच्। अधुना युच् प्रत्ययं वयं पठन्तः स्मः। कृत् युचं कृतं पठन्तः स्मः। सूत्रस्य पदपरिचयं प्राप्नुमः। चलनशब्दार्थात् इत्यस्ति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनम्। अकर्मकात् इत्यपि पञ्चम्यन्तं। चलनञ्च शब्दश्च चलनशब्दौ अर्थौ यस्य सः चलनशब्दार्थः, तस्मात् चलनशब्दार्थात्। सम्यक्। तच्छीलादयः अर्थाः अनुवर्तन्ते, वर्तमानार्थः अनुवर्तते, धातोः प्रत्ययः परश्च इति च अत्र त्रयः अधिकाराः अपि सम्बध्यन्ते। समीचीनं। सूत्रार्थः द्रष्टव्यः। तत्र मूले सूत्रार्थः उक्तः चलनार्थात् शब्दार्थात् च युच् स्यात् इति। पुनश्च अकर्मकात् सः अकर्मकोऽपि भवेत् इति भावः। सम्यक्। चलनशब्दन इति तत्र चलकम्पने इति धातोः युच् युचः योर्नाकुत्यनेन अनादेशः भवति। चल अन चलन सुप्रत्ययः चलनः। एवमेव अग्रे शब्दन इति अग्रे आगमिष्यति। चोपनः इत्यादीनि अपि उदाहरणानि तत्र द्रष्टव्यानि वर्तन्ते। तानि वयं पश्चात् द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च पूर्वकृदन्तप्रकरणस्यास्य त्रयस्त्रिंश एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।